आचार्य पुनः मिक्रोफोन् नास्ति माइक पुनः क्लिक करोतु इदानीं तत्र श्रूयते ओके श्रूयते किल श्रूयते दृश्यते समीचीनम् पुमः कय्यं परे तत् किल इदमेव सूत्रं पुमः कय्यं परे हरि ओम् आम् आचार्य भवतां दर्शनं न भवति किन्तु श्रूयते किल श्रूयते पुमः कय्यं परे पुमः खयि अंपरे इति इदं त्रिपदात्मकं सूत्रं पुमः खयि खयु परे इत्यर्थः अंपरे खयि इति वर्तते एवञ्च वृत्तिः अंपरे खयि पुं शब्दस्य रुः स्यात् इति वर्तते खयु अंपरे खयि खयु परे भवेत् खयु मीन्स खपचटत चटतौ कपयु इति खयु खयु भवति अंपरः भवेत् इदानीं पुं शब्दस्य रुः भवति इति अत्र लिखितं पुं प्लस् कोकिलः इति वर्तते उदाहरणं पुं प्लस् कोकिलः पुं प्लस् कोकिलः इति वर्तते अत्र कोकिलः इत्यत्र ककारः वर्तते स तु ककारः खयु मध्ये अंतर्भूतः एवञ्च खपयु शशस खपचटत चटतौ कपयु इति अल्पप्राण ककारः खयु मध्ये अंतर्भूतः अतः पुमु कोकिलः इत्यत्र खयु परे वर्तते सः खयु अंपरे वर्तते तत्परे पुनः अं वर्तते अम मीन्स ऐवनु रुल्रकु एवोंग आयौ छायवर्ट लन् न्यमगणनम् इति वर्तते तावत् पर्यन्तम् अतः को इति ओकारः वर्तते अतः अंपरे खै वर्तते इदानीं अतः किम् आगच्छति अत्र अनेन सूत्रेण किम् आगच्छति अंपरे खै पुमः रुः स्यात् इति रुः आगच्छति एवञ्च रुः यदि आगच्छति तर्हि पुमु इत्यत्र मकारः गच्छति ऋकारः आगच्छति पुरु कोकिलः इति रूपं भवति पुरु कोकिलः इति भवति पुरु कोकिलः इति स्थिते किं भवति अनन्तरं किं भवति इदानीं पुंस्कोकिलः पुंस्कोकिलः इति रूपद्वयं भवेत् तदिदानीम् उच्यते अंपरे खै पुमः रुः स्यात् पुरु कोकिलः इति अभूत् अनन्तरं यदि अनुनासिकः यदि भवति अनन्तरं पूर्वस्मिन् सूत्रे अनुनासिकात् परो अनुस्वारः इति वर्तते अत्र अनुनासिकः पूर्वस्य तु वा इति सूत्रं पूर्वं निर्दिष्टम् अस्ति अतः अत्र रुप्रकरणे रोः पूर्वस्य अनुनासिकः विकल्पेन भवति इति तस्मिन् सूत्रे उक्तम् एवञ्च अत्र पुरु कोकिलः इति स्थिते पुरु इत्यत्र रेपातु पूर्वमेव किं भवति अनुनासिकः भवति यदि अनुनासिकः भवति तर्हि अनुनासिकः भवति अनन्तरं किं भवति पुरु इति तस्य उच्चारणं कष्टं परन्तु अनुनासिकः तत्र भवति यदि अनुनासिकः विकल्पः इति उक्तं
यदि अनुनासिकः न भवति तर्हि अनुस्वारः आगच्छति। अनुनासिकं विहाय रोः पूर्वस्मात् परः अनुस्वार आगमः स्यात् इति अनुनासिकात् परो अनुस्वारः इति सूत्रेण उक्तम्। अतः किं भवति? अनुनासिकः अनुस्वारः भवति। यदि अनुनासिकः भवति तर्हि एकं रूपं सिद्धं। पुरुकोकिलः इत्यत्र रेपात् पूर्वं यदि अनुनासिकः भवति तदानीम् एकं रूपं भवति। यदि अनुनासिकः न भवति अनुस्वारः भवति तर्हि पुम्रुकोकिलः इति रूपं भवति। अनन्तरं पुम्रुकोकिलः इत्यत्र खरवसानयोर्विसर्जनीयः सूत्रेण किम् आगच्छति? खरि अवसाने च परे पदान्तस्य रेपस्य विसर्गः स्यात् इति उक्तम्। अतः पुरु इत्यत्र रेपस्य पुनः विसर्गः आगच्छति। तत्र विसर्गः आगच्छति। रेपात् पूर्वम् अनुनासिकः अपि तथैव तिष्ठति। एवञ्च पु अनन्तरम् अनुनासिकः अनन्तरं विसर्गः इति तस्य उच्चारणं पुः कोकिलः इति भवति। यदि अनुनासिकः न भवति तर्हि किं भवति? पुंः कोकिलः इति रूपं सिद्ध्यति। पुंः कोकिलः विसर्गात् पूर्वं किम् आगच्छति? अनुस्वारः आगच्छति। एवञ्च पुः कोकिलः पुं कोकिलः इति रूपद्वयं सिद्ध्यति। अनन्तरं किं भवति? अनन्तरं पुनः अस्माभिः सकारः आगच्छति इति पूर्वम् उक्तम्। अतः केन सूत्रेण आगच्छति इदानीं? पुरुकोकिलः पुंः कोकिलः पुं कोकिलः इति अभूत्। अनन्तरं विसर्गः वर्तते। विसर्गः यदि भवति तर्हि विसर्जनीयस्य सः इति सूत्रं भवति। विसर्गस्य सकारः आगच्छति इति अस्मिन् सूत्रे उच्यते। कदा भवति विसर्गस्य सकारः? खरिपरे खरुपरे भवेत्। खपचटत चटतो कपै शसर् तावत्। अतः अत्र कोकिलः इति वर्तते, खरु वर्तते, एवञ्च खरुपरे वर्तते। अतः तत्र ऋकारस्य यः विसर्गः आगतः तादृशविसर्गस्य पुनः सकारः आगच्छति। एवञ्च पुंस् कोकिलः इति एकं रूपम्, अनुनासिकस्य एकं रूपं सिद्ध्यति, अनुस्वारस्य अपररूपं सिद्ध्यति। एवञ्च आहत्य पञ्चरूपाणि सिद्ध्यन्ते। पुनः एकवारं वदामि कथम् इति। प्रथमतः किम् आसीत्? पुं कोकिलः इति आसीत्। पुमः खय्यं परे इति सूत्रम्। अंपरे खै पुमः रुस्यात् इति सूत्रस्य वृत्तिः वर्तते। एवञ्च यद्यपि पुमांश्चासौ कोकिलश्च पुं कोकिलः इति रूपं भवति समासे। यद्यपि पुमान् शब्दः सः, एवञ्च अयं कोकिलः न स्त्री किन्तु अयं पुमान् इति उच्यते। अतः पुमांश्चासौ कोकिलश्च इति समासे कृते पुं कोकिलः इति भवति। तत्र पुं शब्दस्य यद्यपि अत्र पुम् इति कथं भवति? यतः पुमान् पुमांसौ पुमांसः इति शब्दः वर्तते। एवञ्च अयं शब्दः कीदृशः? सकारान्तः पुल्लिङ्गः शब्दः, पुंस् शब्दः। अतः पुमान् पुमांसौ पुमांसः इति रूपं। तत्र पुंस् इति वर्तते। एवञ्च पुमांश्चासौ कोकिलश्च पुं कोकिलः इति न भवति, पुंस् कोकिलः इत्येव भवति। सकारः श्रूयते, पुंस् कोकिलः इति भवति।
अनन्तरं किं भवति संयोगान्तस्य लोपः इति सूत्रेण संयोगान्तं यत्पदं तदन्तस्य लोपस्य इति तत्र वृत्तिः वर्तते अतः पुंसु इत्यत्र सकारस्य लोपः भवति एवञ्च यदि सकारः लोपः भवति अनन्तरं किं भवति अनुस्वारः पुम् इत्यत्र अनुस्वारः वर्तते अतः अनुस्वारः जल्परकत्वं नास्ति अतः अत्र पुम् इति मकारः अवशिष्यते ज्ञातं वा पुम् इति शब्दः इदानीम् अस्माकम् उपलब्धम् एवञ्च पुमिति शब्दः वर्तते अयन्तु इदन्तु पदं भवति एवञ्च पुमः कैयं परे अंपरे कै पुमः रुस्य पुं शब्दः वर्तते पुम् इत्यत्र मकारः वर्तते अतः मकारस्य इदानीं खयु परे वर्तते कोकिलः इत्यत्र ककारः कै वर्णः तत् ककारस्य अनन्तरं किं वर्तते ओकारः वर्तते ओकारः कुत्र अन्तर्भूतः अमु मध्ये अन्तर्भूतः एवञ्च अंपरे खै एवञ्च यस्मात् अमु परः भवति सः खयु वर्णः अंपरे खयु भवति एवञ्च प्रथमतः खै वर्तते तदनन्तरम् अमु वर्तते एवञ्च अंपरे खै इति यदुक्तं तदत्र आगतम् एवञ्च अत्र पुमु इत्यत्र मकारस्य रुः भवति पुरु कोकिलः इति अभूत् पुरु कोकिलः इत्यनन्तरं किं भवति पुमु कोकिलः पुरु कोकिलः इति अभूत् पुरु कोकिलः इत्यत्र अत्र अनुनासिकः पूर्वस्य तु वा इति सूत्रेण रुप्रकरणं वर्तते अतः रोः पूर्वस्य अनुनासिकः विकल्पेन आगच्छति इति उक्तम् अतः पुह्रु कोकिलः इति एकं रूपं सिद्धम् यदि अनुनासिकः विकल्पेन आगच्छति तर्हि अनुस्वारः आगच्छति पुम्रु कोकिलः इति द्वितीयं रूपं सिद्ध्यति अनन्तरं पुम्रु कोकिलः इत्यनन्तरं ऋकारस्य पुनः खरवसानयोर्विसर्जनीयः इति सूत्रेण खरि अवसाने च परे पदान्तस्य रेपस्य विसर्गः इति वर्तते एवञ्च अत्र यः इदानीं रु वर्तते स तु रु पदान्तः रुः भवति एवञ्च पदान्तस्य रेपस्य किं भवति विसर्गः भवति पुंस् इति रूपद्वयं सिद्ध्यते अनुनासिक विसर्ग सहितः एकं रूपम् अनुस्वार विसर्ग सहितः अपरं रूपम् इति रूपद्वयम् अस्माकं निष्पन्नम् अनन्तरं किं भवति इदानीम् अनन्तरं विसर्जनीयस्य सः इति उत्तरत्र सूत्रं वर्तते यत्र विसर्गः वर्तते तादृश विसर्गस्य खरु यदा परे भवति तदानीं सकारः आगच्छति इति उक्तम् अतः पुंस् कोकिलः इति अनुस्वार सहितः एकं रूपम् अनुनासिक सहितः अपरं रूपम् इति रूपद्वयं सिद्ध्यति पुनः एवञ्च पुं कोकिलः इति एकं रूपं पुरु कोकिलः इति अपरं रूपं पुम्रु कोकिलः इति अनुस्वार सहितः तृतीयं रूपं पुम्रु कोकिलः इति अनुस्वार सहितः अनुनासिक अनुस्वार सहितः एकं रूपं पुंस् कोकिल पुः कोकिलः इति पुः कोकिलः इति चतुर्थः रूपं भवति पुंस् कोकिलः इति पंचमः रूपं सिद्ध्यति इति वर्तते इदानीं श्रुतं वा आं सर्वं श्रुतं समीचीनं श्रुतं वा इदानीं प्रश्नः वर्तते चेत् पृच्छतु Анна, можете кратко повторить на русском или английском, пожалуйста, как вот эти 5 форм появились? Я немножко не поняла про 5 форм, я на сайте вижу 2 формы. Да, я тоже не поняла.
Почему их 5, почему их не 2? В книге надо смотреть в Доре, там есть они все. इदानीं त्रिविक्रमः रूपं कथं भवति इति वदतु। किं रूपं? तेषु किं रूपं? सर्वं पुंस्कोकिल। तत्र पुस्तके सर्वं लिखितं। वदतु। प्रथमतः पुंकोकिलः अस्ति रूपं, तदनन्तरं पुमाखयं परे सूत्रेण पुर् मकारे आगच्छति खया परे अम्परे खयि। तदनन्तरम् अत्र अनुनासिकपूर्वस्य तु वा रकारस्य रकारात् पूर्वं रकारस्य रकारात् पूर्वम् अनुनासिका आगच्छति अथवा अनुनासिकात् परो अनुस्वारः अपि भवितुमर्हति। विकल्पः भवति यदि अनुस्वारः आगच्छति। तर्हि रूपद्वयं पुङ् कोकिलः, तदनन्तरम् अनुस्वारसहितः पुं कोकिलः। समीचीनं। तदनन्तरं यदि सूत्रं खारवसनयो विसर्जनीयः करिष्यामश्चेत् तर्हि पुं अनुस्वारस्थाने रकारस्य निष्कासनं भवति, तदनन्तरम् अनुस्वारे चन्द्रबिन्दु पुं कोकिलः अथवा पुं कोकिलः इति रूपं। तदनन्तरम् अपि यदि सम्पुङ्कानां सो वक्तव्या भवति तत् रूपम् अपि रूपद्वयं सिद्ध्यति, पुंस् कोकिलः अथवा पुंस् कोकिलः, तत्र सकारः आगच्छति इति तत्र पुस्तके लिखितम्। समीचीनम्। एवञ्च पुंस् कोकिलः तत्र अनुस्वारसहितः एकं रूपम्, अनुनासिकसहितः अपरं रूपं सिद्ध्यति। अनन्तरं किं वर्तते भवतां पुस्तके प्रायः नास्ति इति मन्येऽहं। किमिति ख्यान्यादेशे न इति वार्तिकम्। नास्ति, तत् नास्ति। नास्ति। पुं शब्दः एव पुमान् पुमांसो पुमांसः इति शब्दः। पुंसः ख्यानं पुंसः ख्यानं पुंख्यानम् इति रूपं भवति। पुंसः ख्यानं षष्ठी विभक्तिः पुंसः इति रूपं। पुंसः ख्यानं पुंख्यानम् इति रूपं सिद्ध्यति। तत्र पुनः पुम् इति वर्तते। पुमक्कय्यं परे इति सूत्रेण तत्र पुनः खयि परे अम्परे खयि पुमः रुहु न भवति। इदानीं रुहु न भवति यतः ख्यानादेशे न इति वार्तिकं वर्तते। अतः तत्र इदानीं मकारस्य ऋत्वं न आगच्छति, पुंख्यानम् इत्येव सिद्ध्यति। पुम् इत्यत्र मकारस्य अनुस्वारः भवति, पुंख्यानम् इति रूपं सिद्ध्यति। पूर्ववत् रूपं न सिद्ध्यति। यद्यपि पुं शब्द एव, परन्तु ख्यानम् इति यदि ख्यानं भवति परे तदानीं पुनः अत्र न आगच्छति इति वार्तिके तस्य निषेधः कृतः। एवञ्च अत्र मकारस्य ऋत्वनिषेधः। अनन्तरं पुमः कय्यं परे नश्चव्यप्रशान् इति सूत्रम्। अम्परे छवि नान्तस्य पदस्य रुहु न तु प्रशान् शब्दस्य। अन्न आचार्य अन्न सर्वं ज्ञातं किल? अवगच्छामि। अवगच्छति। इदानीम् अन्ये न सन्ति किल? पद्मावती अस्ति, सापि अवगच्छति। रष्यन् भाषायां वक्तव्यं वा? Анна, वक्तव्यं। त्रिविक्रम शीघ्रं वदतु। शीघ्रं वदतु वा?
Ну что? Ну там все просто. Просто 4 разные сутры применяется, там, или даже 5. В книге все описано. Там просто Вот вы это мне 4. расскажите, пожалуйста, что в книге описано сейчас на русском языке. Ну, в книге написано, что мы можем получить вот это вот пум кокилага, если мы сначала применяем с вами, так, где-то назад. Вот, если мы применяем вот эту самую сутру данную, пумаххаям паре, то есть у нас получается наша, когда есть ам, когда идет дальше кай, паре, то вот это вот самое ам, там получается эр у нас появляется. Получается у нас пур кокилага. Ну вот с этими двумя понятно то, что вы объяснили. Пум с анунасика и анусвара, это понятно. А остальные? Ну, а Откуда остальные берутся? вот тоже здесь по анунасика паронусварага, или две тут есть, анунасика пурвасятува. То есть у нас там появляется вместо вот этого самого, значит, перед р появляется анунасика или анусвара. Появляется пумр кокилага или пумр кокилага. Мгм. Вот это вот две формы, еще такие есть, получается. Ну и вот и все. Вроде бы. Потом ре уходит, вместо нее встает висарга, Да. а висарга потом меняется сутрой Кхаравасана Да, Кхаравасана Висарджания, да. на с. Вот, и получились пум с кокила и пум с кокилах. А еще А остальные? еще какие рупы, я тоже не поняла. 5 форм, смотрите, 5 форм у нас. У нас форма, значит, Двойная «с», которая? кокилага, пумр кокилага, пумр Но это же не конечная кокилага. форма. А? Это же не конечная форма. Нет, какая, конечно. Ну, с С R, R. конечно. С R Ачарья говорил, по-моему, что с R конечная, если я не ошибаюсь. Уточните, пожалуйста. Сейчас, где микрофон? Ачарья, татра антимам рупам пумр кокилаха апи, татра пумр кокилаха, тат апи антимам рупам. अस्माभिः पुंस्कोकिलः Ага. अनुस्वारसहितः एकं रूपम् अनुनासिकसहितम् अपरं रूपम् पुंस्कोकिलः Две рупы эва. तदेव अन्तिमं Рупа двоям кевалам? नैव तत्र विकल्पः भवति किल अतः पञ्चरूपाणि इति उच्यन्ते Ну я же сказал, что 5 форм. अतः इयम् अन्तिमरूपं द्वयम् इति न पुंस्कोकिलः पुंकोकिलः इति अनुनासिक अनुस्वारसहित रूपद्वयं यत् सिद्ध्यति तत् एकः प्रकारः एकः प्रकारः ततः पूर्वं किं भवति विसर्गसहित अनुस्वारसहित विसर्गः पुंकोकिलः इति भवति तत् अन्यस्मिन् चतुर्थप्रकारे रूपद्वयं भवति तृतीयप्रकारे पुनः रूपद्वयं भवति द्वितीयप्रकारे एकं रूपं भवति प्रथमप्रकारे एकं रूपं भवति इदानीं पुनः वदामि प्रथमप्रकारे पुं कोकिलः एवमेव वर्तते अत्र यतः अनुनासिकः विकल्पः इति उक्तम् अतः पुं कोकिलः इति अनुनासिकः यदि आगच्छति तर्हि ऋत्वं पुमक्कय्यं परे इति सूत्रेण ऋत्वम् अवश्यम् आगच्छत्येव अतः पुं पुरु कोकिलः इति भवति प्रथमं रूपं पुरु कोकिलः इति पुरु कोकिलः इत्यनन्तरं पुनः रेपात् पूर्वम् अनुनासिकः भवति चेत् अनुस्वाररूपम् अनुस्वारः भवति चेत् अनुस्वारस्य रूपम् इति रूपद्वयम् एकस्मिन् प्रकारे रूपद्वयं सिद्ध्यति अनन्तरं रेपस्य यदा विसर्गः भवति तदानीं पुनः अनुस्वारसहितः अनुनासिकसहित विसर्गरूपम् इति रूपद्वयं सिद्ध्यति अनन्तरं किं भवति विसर्गस्य पुनः सकारः आगच्छति अतः संपुङ्कानां सो वक्तव्यः इति वर्तते
अतः सः इति सकारः यदि आगच्छति तर्हि अनुनासिकसहित सकाररूपम् एकम् अनुस्वारसहित सकारसहितम् अपरं रूपम् इति पञ्चमप्रकारेपि रूपद्वयं सिद्ध्यति। पूर्णरूपं तदेव पुंस्कोकिलः इति तदेव। आम्। अनन्तरं नश्चव्यप्रशान् अंपरे छवि नान्तस्य पदस्य रुस्या न तु प्रशान् शब्दस्य इति तैरुक्तं। नान्तस्य पदस्य रुः भवति इति उक्तं। नकारान्तं यत् पदं वर्तते तस्य रुः भवति इति उक्तं। कदा भवति? छौ परे भवेत्, छौ अनन्तरम् अं पुनः भवेत्, अतः अंपरे छवि इति उक्तं। छौ नाम किं? खपचटत चटतौ इति खपचटत चटतौ कपयु इति छौ इति महाप्राणचकारः वर्तते। ततः आरभ्य कपयु इत्यत्र यकारपर्यन्तं छै भवति। एवञ्च छै परे छौ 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 मीन्स् कपचट कपयु शससत् हल् इति वर्तते। किं खपचटत चटतौ तावदेव। कपचट खपचटतौ इति वर्तते। छौ इत्यस्य वकार इत् पर्यन्तम् एव छौ वर्णः। अतः तस्य परः किं भवेत्? अं भवेत्। अं मीन्स् ऐवणु रुल्रुकु एवं अयव छयवट् लन् ञमगणनं तावत्पर्यन्तम्। अतः इदानीं एतत् पश्यामः। अत्र ज्ञायते इदानीं चक्रिं स्त्रायस्व इति वर्तते। चक्रिं स्त्रायस्व इत्यत्र कथं भवति इति इदानीम् अस्माकं रूपं सिद्ध्यति। अन्यत् श्राङ्गिञ्छिन्दी इति वर्तते। चक्रिं स्थायस्व इति रूपं रूपद्वयं वर्तते। चक्रिन त्रायस्व चक्रिं स्त्रायस्व इति रूपद्वयं सिद्ध्यते। चक्रिन त्रायस्व इति वर्तते। चक्रिन् इत्यत्र नान्तं पदं तत्परः रुः भवति। किं भवति तदानीं? चक्रिंरु त्रायस्व इति अभूत्। अनन्तरं किं भवति? चक्रिणुत्रायस्व इति वर्तते। तत्र पुनः अनन्तरं किम् आगच्छति? अन्ना वदतु। अनुनासिक चक्रिं सकारः नैव अनुनासिकः चक्रिन् ऋ इति आगच्छति किल। चक्रिन् इत्यत्र नकारः गच्छति, रुः आगच्छति। चक्रिर् त्रायस्व इति अभूत्। अनन्तरम् इदानीं चक्रिर् इत्यत्र ऋकारात् पूर्वम् अत्र अनुनासिक पूर्वस्य तु वा इति सूत्रम्। इदानीम् अनुरुप्रकरणे रोः पूर्वस्य अनुनासिकः विकल्पेन भवति। अतः चक्रिर् इत्यत्र रु इत्यतः पूर्वम् अनुनासिकः आगच्छति अथवा अनुस्वारः आगच्छति। अनन्तरं किं भवति? रु इत्यस्य पुनः विसर्गः भवति। कथं विसर्गः भवति? कर्वसानयोर्विसर्जनीयः इति सूत्रेण विसर्गः भवति। विसर्गः यदि भवति चक्रिं त्रायस्व इति विसर्गसहित अनुस्वार सहित रूपं विसर्ग सहित अनुनासिक सहितं रूपं द्वयं सिद्ध्यते। अनन्तरं विसर्गस्य किम् आगच्छति? सकारः आगच्छति। केन सूत्रेण आगच्छति? विसर्जनीयस्य सः इति अन्यत् सूत्रम् उपलब्धम् अत्र। तत्र संपुङ्कानां सो वक्तव्यः इत्यत्र सं पुं कान् शब्दस्य केवलम् उक्तं, चक्रिन् इति शब्दस्य न उक्तम्। अतः इदानीं विसर्गस्य विसर्जनीयस्य सः इति सूत्रेण
खर्परे विसर्ग सकारः आगच्छति चक्रिंस्त्रायस्व इति रूपं सिद्धम् अनुनासिकसहितम् एकं रूपम् अनुस्वारसहितम् एकं रूपम् इति रूपद्वयम् उपलब्धम् ज्ञातं वा सुलभं वर्तते अत्र अन्ना वदतु अहं सहायं करोमि तत्र सर्वाणि पदानि यानि नकारः येषां नकारः अन्ते अस्ति एवञ्च नान्तं पदं नान्तं पदं अन्यत् पदं च तथा च तथा नैव न इदानीं कथं वक्तव्यम् इदानीं चक्रिन् त्रायस्व इति वर्तते चक्रिन् इति पदं नान्तं पदम् अस्य इदानीं नकारस्य रुः आगच्छति केन सूत्रेण नश्च व्यप्रशान् इति सूत्रेण कदा आगच्छति नकारस्य रुः इति चेत् अम्परे छवि भवेत् इति उक्तम् अतः त्रायस्व इत्यत्र त्रा इति तु ऋ त्रा इति वर्तते तत् छौ वर्णे अन्तर्भूतः अनन्तरम् अमु परे ततः अमु परे वर्तते अतः अत्र किम् आगच्छति चक्रिमुरु इत्यत्र नकारस्य रुः आगच्छति चक्रिर् इति प्रथमतः रु इत्यस्य आगमनं वक्तव्यम् अनन्तरं यदा रुः आगच्छति रेपः आगच्छति तदनन्तरं किं भवति अत्र अनुनासिकः पूर्वस्य तु वा इति सूत्रेण ऋकारात् पूर्वम् अनुनासिकः विकल्पेन भवति यदि अनुनासिकः भवति तर्हि अनुनासिकः न भवति चेत् अनुस्वारः आगच्छति अनन्तरं रु इति वर्तते ऋकारस्य किं भवति इदानीम् अनेन तत्र विसर्गः आगच्छति केन सूत्रेण विसर्गः आगच्छति ऋकारस्य कर्वसानयोर्विसर्जनीयः इति सूत्रेण रेपस्य विसर्गः भवति इति उक्तम् अतः विसर्गः आगतः विसर्ग आगत अनन्तरं किं सिद्धं भवति इदानीम् अनुनासिक विसर्ग सहितं रूपम् अनुस्वार विसर्ग सहितं चक्रिंस्त्रायस्व इति रूपम् अनन्तरं सकारः विसर्गस्य आगच्छति केन सूत्रेण विसर्जनीयस्य सः इति सूत्रेण आगच्छति एवञ्च चक्रिंस्त्रायस्व चक्रिंस्त्रायस्व इति रूपद्वयम् इदानीं सिद्धम् वदति वा यदि अन्ना न वदति तर्हि पद्मावती वदति अहं किं करोमि मन्दभाग्यः झटिति सा वदति वदतु पद्मावती आचार्य अहं नावगच्छामि आगच्छति नैव इदानीं पद्मावती एवं करोतु इदानीम् आरम्भं करोतु अनन्तरम् अत्यन्तं सुलभं भवति इदानीं वदतु चक्रिन् त्रायस्व वदतु चक्रिन् त्रायस्व चक्रिन् त्रायस्व इति रूपं वर्तते वदतु चक्रिन् त्रायस्व इति रूपं वर्तते एवञ्च चक्रिन् इति पदं नान्तं पदम् चक्रिन् इति नान्तं पदम् ज्ञातं वा नान्तं पदं नाम आम् एतत् ज्ञातं नकारः अन्ते वर्तते अतः नान्तं पदं चक्रिन् पदम् इदानीं किम् आगच्छति नश्च व्यप्रशान् इति सूत्रं वर्तते अस्मिन् सूत्रे नान्तस्य पदस्य रुः आगच्छति इति उक्तम् चक्रिन् इति पदं नकारान्तं पदम् अतः नकारः गच्छति रुः आगच्छति वदतु नश्चव्यप्रशान् इति सूत्रेण नकारान्तपदस्य
नकारस्य ज्ञातं वा नकारान्तपदं चक्रिन् पदम् आम् आम् इति तत्र केवलं नकारस्य रुः आगच्छति नकारस्य रुः आगच्छति चक्रिन् इत्यत्र नकारः गच्छति yes ऋकारः रेपः आगतः चक्रिर् त्रायस्व चक्रिर् त्रायस्व इति अभूत् इदानीं रु इति वर्तते किल अतः अत्र अनुनासिकः पूर्वस्य तु वा इति सूत्रेण यत्र रुः भवति तत् पूर्वं किं भवति अनुनासिकः भवति तदनन्तरम् अत्र अनुनासिकः पूर्वस्य तु वा इति सूत्रेण रुः परे अनुनासिक आगच्छति विकल्पेन आगच्छति यदि अनुनासिकः न आगच्छति तर्हि चक्रिर् त्रयस्व अनुनासिकः यदि न आगच्छति तर्हि अनुस्वारः आगच्छति वदतु अत्र अनुनासिकः सूत्रेण अनुनासिकः आगच्छति विकल्पेन यदि अनुनासिकः नागच्छति तर्हि अनुस्वारः आगच्छति करेक्ट एवञ्च किं रूपं सिद्धम् इदानीं चक्रिमुत्रायस्व इति अभूत् रु इति वर्तते अनन्तरं रु इत्यस्य किम् अभूत् इदानीं करवसानयोर्विसर्जनीयः खरवसनयोर्विसर्जनीयः इति सूत्रेण अस्मिन् सूत्रे किम् उच्यते खरि अवसाने च परे रुः रेपस्य विसर्गः आगच्छति पदान्तस्य रेपस्य विसर्गः आगच्छति अत्र चक्रिर् इति पदान्तरेपः वर्तते अतः रेपस्य यदि विसर्गः भवति तर्हि अनुनासिकसहितविसर्गः अनुस्वारसहितः विसर्गः इति रूपद्वयं भवति वदतु अनन्तरं खरवसानयोर्विसर्जनीयः इति सूत्रेण रेफस्य विसर्गः भवति and चक्रिम्र विसर्गः आगतम् तद् रूपं वक्तुं न शक्यते अतः कथं वक्तव्यम् अनुस्वारसहित विसर्गसहित रूपम् एकम् अनुनासिक विसर्गसहितम् अपरं रूपम् एवं किल अनन्तरं किं भवति इदानीं विसर्गस्य किं भवति विसर्जनीयस्य सः इति सूत्रेण सकारः आगच्छति वदतु विसर्गः वर्तते किल वर्तते रु इत्यस्य विसर्गः आगतः किल करवसानयोर्विसर्जनीय इति सूत्रेण रु इत्यस्य विसर्गः आगतः इति उक्तं किल त्वया सर्वं विस्मृतम् अहं कः इति जानाति वा पुनः एकवारं वदतु चक्रिन् त्रायस्व शीघ्रं वदतु अहं वदामि चक्रिन् त्रायस्व तदनन्तरं I have to find this sutra नश्चव्यप्रशान् इति सूत्रेण नकारस्य रु आगच्छति अर्थात् रेपः आगच्छति तदनन्तरं अत्र अनुनासिकः पूर्वस्य तु वा इति सूत्रेण अनुनासिकः भवति कस्य भवति रोः परे रोः परे इत्यपि भवति रोः पूर्वं भवति अनन्तरं अनुनासिकः यदि न आगच्छति अनुस्वारः आगच्छति एवं चेत्
अनुस्वारसहितः अनुनासिकसहितः रूपद्वयम् अभूत् इदानीं। रेपस्य किं भवति इदानीं? Пумах каям паре. नैव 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 तद् मास्तु Харавасанайор висарджани. इति विसर्गः आगच्छति। Репхася रेपः висварга. गच्छति, रेपः गच्छति। Рупаха двоям вартате रूपद्वयं किम्? чакримах हा, and with anuswara or with anunasika. विसर्गसहित अनुनासिकसहित रूपम् एकं, विसर्गसहित अनुस्वारसहितम् अपरं रूपम् इति रूपद्वयम्। अनन्तरं विसर्गस्य पुनः वदतु, विसर्गस्य पुनः Я забыла. विसर्गस्य पुनः विसर्जनीयस्य सः इति सूत्रेण सकारः आगच्छति। Вот это. तद्वदतु। Висарджанияся саха тена сутрена विसर्गस्य सकारः आगच्छति। एवञ्च विसर्गः गतः इदानीं। किम् अवशिष्टम् इदानीं? सकारसहित अनुनासिक and सकारसहित अनुनासिक or अनुस्वारसहित द्वयं सकारसहितं रूपद्वयं सिद्धं। तदेव उच्यते। किम् उच्यते? चक्रिंस्त्रायस्व चक्निंस्त्रायस्व इति रूपद्वयं सिद्धम्। इदानीं रष्यन् भाषायां वदतु। Я думаю, что все поняли раньше, чем я, как это все получается. У нас был чакрин траясва. Я просто путаюсь в этих сутрах. Потом у нас берется 91-я сутра, да? Или нет? Атра анунасиках пурвасья? Нет, другое что-то сначала. Сначала она у нас на «р» как-то заменяется. По какой сутре, я уже не помню. Потом перед этой «р» появляется анунасика или анусвара. Вот. И получается чакриммур, либо с анунасика, либо с анусвара. И потом по сутре какой-то еще у нас вот это вот «р» заменяется на висаргу сначала. Харавасанайо висарджанияха сутра. Вот, харавасар. Вот по ней она заменяется на висаргу, а потом по висарджания саха она заменяется на «с». И получается две формы с «с» на конце, и перед ней либо анусвара, либо анунасика. Чакримстрайса. И это все перед кхай. То есть кхап-хач-хат-хат-ха. И помимо слова прошан, 3 исключения, там должно быть прошан, потом там должно быть на ам заканчиваться и заканчиваться на н, исключая слово прошан, и должно быть, значит, следовать буквой чхав пратьяхары, включать букву чхай, чхав, или же заканчиваться ам пратьяхара должна следовать. Даже 5 получается. О, इदानीम् एतद् ज्ञातं किल? प्रशान्तनोति इत्यत्र पुनः प्रशान्त शब्दस्य यद्यपि नकारान्तं पदं प्रशान्त पदं, परन्तु तत्र रुः न आगच्छति। कुतः न आगच्छति? नश्चव्यप्रशान् इत्यत्र नः छवि अप्रशान् इति उक्तम्। प्रशान्त शब्दस्य नकारस्य रुः न आगच्छति इति उक्तम्। अतः प्रशान् तनोति इत्यत्र तथैव तिष्ठति, रुः न आगच्छति। यदि रुः न आगच्छति तर्हि अनुस्वारस्य अनुनासिकस्य अवकाशः न भवति। अनन्तरं पदस्य इति किं? हन्ति इति वर्तते। हन्ति हतः घ्नन्ति इति अनहिंसागत्योः रूपं, क्रियापदस्य रूपं। हन् धातुः हन् प्लस् ति इति वर्तते।
हनु प्लस ति इति स्थिते हनु इति नकारान्तं पदं न धातुस्वरूपम् एव हनु इति वर्तते। हन्ति इति पदं भवति, हनु इति पदं न भवति। अतः हनु इत्यत्र विद्यमानस्य नकारस्य नश्चव्यप्रशान् इति सूत्रेण रेपः न भवति। यतः नश्चव्यप्रशान् इति सूत्रे नान्तस्य पदस्य रेपः इति उक्तम्। हनु इति नान्तं पदं न नकार नान्तं पदं न नान्तं प्रातिपदिकं भवति तावदेव। एतत् पदं न भवति, नान्तं पदं न। पदं कदा भवति? सुप् सहितं तिङ् सहितं चेत् पदं भवति। सुप् तिङन्तं पदं सुबन्तं तिङन्तं च पदसंज्ञं स्यात् इति वर्तते। अतः सुबन्तम् अपि न तिङन्तम् अपि न। अतः हन् इत्यस्य पदत्वं नास्ति। अतः पदस्य इति उक्तम्। अन्यथा हनु इत्यत्र नकारः गच्छति, ऋकारः आगच्छेत्। अतः पदम् इति शब्दः तत्र निक्षिप्तः। तदभूत्। इदानीम् अन्यत् वदामि, तद्वदेव रूपं। श्राङ्गिन् छिन्दी इति वर्तते। ओ कथम्? इदानीं कुमुदाक्षः वदति वा? कुमुदाक्षः कुमुदाक्ष तद् ज्ञातं वा? न ज्ञातं। न ज्ञातं। किं न ज्ञातं? चक्रिं स्थायस्व? Everything. I'm not in good. Not yes. in good. Yes. No, अन्ना अनन्तरं वदति। अहं वदामि। अन्ना वदति। अन्ना ज्ञातं किल? आम् आचार्य। इदानीम् अन्यत् रूपं वदामि। अन्ना एवं त्रिविक्रमः सम्यक् शृणोतु, पद्मावती अपि। अन्यत् रूपम् अत्र अधिकं रूपद्वयं एक्स्ट्रा भवति। इदानीं पश्यतु। शार्ङ्गिन् छिन्दी इति वर्तते। किं? शार्ङ्गिन् छिन्दी इति वर्तते। शार्ङ्गिन् छिन्दी इत्यत्र शार्ङ्गिन् इति नकारान्तं पदम्। अतः शार्ङ्गिन् छिन्दी इत्यत्र नश्चव्यप्रधान् इति सूत्रेण नकारस्य ऋत्वम् आगच्छति, रेपः आगच्छति, नकारः गच्छति। शार्ङ्गिर् छिन्दी इति रूपं सिद्धम्। शार्ङ्गिर् छिन्दी इत्यत्र रेपात् पूर्वं किम् आगच्छति? अत्र अनुनासिकस्य तु अत्र अनुनासिकः पूर्वस्य तु वा इति सूत्रेण रेपात् पूर्वम् अनुनासिकः आगच्छति। शार्ङ्गिन् छिन्दी इति विकल्पेन अनुनासिकः आगच्छति इति उक्तम्। अतः यदि अनुनासिकः न आगच्छति तर्हि अनुस्वारः आगच्छति। शार्ङ्गिन् छिन्दी इति अनुनासिक सहित रेप सहित रूपं भवति। एकं रूपम्, अनुनासिक सहित रेप सहितम् अपरं रूपम् इति रूपद्वयं भवति। अनन्तरं शार्ङ्गिर् इत्यत्र रेपस्य करवसानयोर्विसर्जनीयः इति सूत्रेण रेपस्य विसर्गः आगच्छति। एवञ्च अनुनासिक सहित विसर्ग सहितम् एकं रूपं शार्ङ्गिन् छिन्दी इति। अनन्तरं यदि अनुनासिकः नागच्छति तर्हि विसर्ग सहित अनुस्वार सहितम् अपरं रूपं शार्ङ्गिन् छिन्दी इति रूपम्। अनन्तरं विसर्जनीयस्य सः इति सूत्रेण विसर्गस्य यदि सकारः आगच्छति तर्हि शार्ङ्गिन् छिन्दी इति अनुनासिक सहित सकार सहितम् एकं रूपम्, अनुस्वार सहित सकार सहित शार्ङ्गिन् छिन्दी इति अपरं रूपम्। अनन्तरं पुनः किं भवति? अत्र छिन्दी इति छकारः वर्तते, महाप्राण छकारः वर्तते। शार्ङ्गिम् इत्यत्र सकारः वर्तते।
एवञ्च स्तोष्टुनाश्चुः इति सूत्रम् सकारतवर्गयोः शकारचवर्गाभ्यां योगे शकारचवर्गौ स्तः इति वर्तते। अतः इदानीं सकारस्य किं भवति चकारपरकत्वात् शकारः आगच्छति शार्ङ्गिंश् छिन्दि इति शकार अनुस्वार अनुनासिक शकार सहितम् एकं रूपम् अनुस्वार शकार सहितम् अपरं रूपं सिद्ध्यति। अनन्तरं पुनः शार्ङ्गिंश् छिन्दि इत्यत्र शकारः वर्तते किल तस्य पुनः षष्ठोटि इति सूत्रेण शस्य पदान्तस्य शस्य छो वा स्यात् अटि इति वर्तते। अतः शकारस्य पुनः यदि इदानीं छकारः आगन्तव्यं परन्तु अत्र शकारस्य चकारः न आगच्छति छिन्दि चकारः न आगच्छति यतः तत्र षष्ठोटि इति सूत्रे किमुक्तं शः शः छः स्यात् अटिपरे इति उक्तम्। अत्र अटिपरे वर्तते वा नास्ति अतः छिन्दि इति चकारः वर्तते। अतः अत्र षष्ठोटि इति सूत्रेण शकारस्य पुनः महाप्राणचकारः न आगच्छति शार्ङ्गिंश्छिन्दि इति रूपद्वयं सिद्ध्यति। एवञ्च आहत्य अन्न पश्यतु आहत्य कति रूपाणि इति अहं वदामि। प्रथमं शार्ङ्गिन् छिन्दि नकारस्य नश्चव्यप्रसानि इति सूत्रेण ऋत्वम् आगतं शार्ङ्गिर् छिन्दि अत्र अनुनासिकस्य पूर्वस्य वा इति सूत्रेण पूर्वम् अनुनासिकः शार्ङ्गिर् छिन्दि विकल्पयत्वात् मूलस्वारः इति अनुस्वारस्य अनुनासिकः यदि न आगच्छति तर्हि अनुस्वारः आगच्छति शार्ङ्गिर् छिन्दि इति रूपम्। अनन्तरं रेपस्य पुनः खरवसानयो विसर्जनीयः इति सूत्रेण यदि विसर्गः आगच्छति शार्ङ्ग्युः छिन्दि इति रूपम्। अनुनासिक सहित विसर्ग सहितं रूपम् अनुस्वार सहित विसर्ग सहितम् अपरं रूपम्। अनन्तरं विसर्गस्य विसर्जनीयस्य सः इति सूत्रेण यदि सः आगच्छति तर्हि अनुनासिक सहित सकार सहितं रूपम् अनुस्वार सहित सकार सहितम् अन्यद् रूपम्। अनन्तरं पुनः अधिकम् अत्र चक्रिंस्त्रायस्व इति वर्तते ततोपि किञ्चित् अधिकम् अत्र सकारस्य पुनः स्तोष्टुनाश्चुः इति सूत्रेण यदि शकारः आगच्छति शाङ्ग्युंश्छिन्दि इति अनुनासिक सहित अनुस्वार सहितं रूपद्वयं सिद्ध्यति। शार्ङ्गिंश्छिन्दि तदेव रूपं सिद्धम्। ज्ञातं वा? इत्युक्ते तत्र श्चुत्वं भवति वा? अधिकं भवति यतः सकारस्य चकारः वर्तते सकारतवर्गयोः शकारचवर्गाभ्यां मध्ये शकारचवर्गौ स्तः इति वर्तते। अतः सकारः गच्छति चक्रिंस्तायस्व इत्यत्र सकारः आसीत् अत्र तकारः आसीत् परे शकारः नासीत् चवर्गोऽपि नासीत् अत्र चवर्गः परे वर्तते। अतः शकारः आगच्छति सकारस्य शार्ङ्गिंश्छिन्दि इति रूपम् अधिकं भवति। त्रिविक्रमः जानाति? अन्ना? आम् तत्र तत् समानं कार्यं गच्छति तदनन्तरं श्चुत्वमपि आगच्छति अधिकम् आगच्छति। इदानीं रष्यन् भाषायां किञ्चित् वदतु। Может, лучше на английском, чтобы кому дальше тоже было понятно? Okay. I speak in English. Okay. So, for example, if you take an example, Chakrin Yogaha Trayasva, so by the Sutra Naschavya Prashan, 95th Sutra, Nakara na padam tat Nantat padam nakarasya stane ruhu agacchati. Tadanantaram atra anunasikah purvasya tuva ruho stane roho purvam anunasika athava anusvaraha agacchati. Не получается на английском.
Vikalpena. Okay. In English. So, Kamodaksh, do you understand? So before the Nakara, by the sutra number 91, Anunasikaha Purvasyatva, before the Ru, Chakrir, so before the last Rakara, Anunasika Athava Anuswara Gachati, Chakrimr Athava Chakrimr, so Anunasika or Anuswara. Tadanantaram 92nd Sutra, Anunasika Tvaronuswaraha. Another form we derive, it will be Chakrim Raha. So it is both Anunasika and Anuswara will appear there around Rakaraha. Trivikrama is correct? Chakrim Raha, something like that. Чакри. Перед у нас Анунасика Пурваси мы получаем Чакрингр. А потом Висарга. Да. Да. So Anunasika before Rakara and Visarga after Rakara. So it is kind of 93. Каравасанайо. 93. 90. Okay. By the 90. Висарга вместо Ракары. Не-не-не, она сначала потом встает. Нет? Не-не-не, она заменяется вот по этой Репхася Висаргаха. То есть ее замена Висарга. А там две анунасики еще должны быть же. Нет? Ну, они перед ней, анунасики остаются. Okay, so we have a form Chakrim Raha. So instead by the Sutra 93, Visarga will come. So Ra will go and Visarga will come. Chakrim plus Visarga. And after that, by the Sutra Visarjaniyasya Saha, instead of Visarga, Sakaraha Agachati. So it will be Chakrings. And in this case, the final form will be Chakrim Strayate with Anuswara or Anunasika in between. And in the case with the last example Acharya told about Sharngin Шарнгин Чинотти. Sharngin Chindi. So it is the same order, but at the end will come Shtutvam. So it will be Visarga Siastane Sakaraha Gachati, Tadanataram Sakara Yohostane Shakaraha Gachati. Before Cha, Visarga, right? So instead of Visarga, Chakara will come, right? Шакара. И потом он объяснил, почему щайна не превратится в че, а я не поняла, почему. Шакрим. Анусвара превращается, вернее, идет накара. Накара превращается. Идет Будхиман. Не, подождите, сейчас, где это было? Ну, здесь как вот пример в книге есть похожие. Раджан Чинати. Вот, у нас накара идет, вот, и накара превращается в эту вот анусвару или вот, ну, анусвару или чандрабинду на ее месте, то есть раджанс чиноти, вот, и нет, она получается становится n, вот это n, она становится как бы и анусварой, и щ, вот так вот это лучше запомнить. So final form is just Раджам то есть Чиноти. Прям запомнить, да. Раджам Чиноти. Something like that? Касмин Шчит. Nakara and Anuswara or Chandrabindu. Tatra Chandrabindu, not Anuswara. Should be. No, Vikalpena. Chandrabindu or Anuswara. Chakara is is easier, but Cha, there is a Cha. Is it?
Is it example with cha? Which one? शार्ङ्गिन् छिन्दी तत्र महाप्राणचकारः अनन्तरं पुनः चकारः न आगच्छति. So final form is shargim chindi. छिन्दी करेक्ट. शकारः तत्र उच्चार्यते. हाँ. शकारः उच्चार्यते अनन्तरं शकारस्य किमपि न आगच्छति. Почему она не приходит потом? Почему она в че не превращается перед чха? Тоже अनन्तरं इदानीम् अम्परे खै इति उक्तं किल. कुत्र अम्परे नश्चव्यप्रशान् इति सूत्रे अम्परे छवि नकारान्तस्य पदस्य रुस्यात् इति उक्तम्. अम्परे छवि इति कुतः उक्तम् इति चेत् अर्थात् छौ परे भवेत् अनन्तरं छौ अनन्तरम् अं भवेत् इति उच्यते. अतः शार्ङ्गिन् छिन्दी इत्यादिषु भवति. परन्तु इदानीं सन सरुः इति वर्तते. सन सरुः तु सा रुः सरुः. सरुः नाम खड्गमुष्टिः इति उच्यते. खड्गस्य मुष्टिभागः यः वर्तते हस्तेन गृह्यते अस्माभिः सः भागः संस्कृतभाषायां सरुः इति उच्यते. तु सा रुः सरुः. तत्र इदानीं पश्यतु सन् इति वर्तते. सन् इति नान्तं पदमेव. परन्तु अत्र नान्तस्य पदस्य नश्चव्यप्रशान् इति सूत्रेण ऋत्वं न आगच्छति. कुतः न आगच्छति? अम्परे छवि इति उक्तम्. सरुः इत्यत्र तकारः वर्तते चौवर्णः. चौवर्णस्य परे अं भवेत्. परन्तु अत्र सकारः वर्तते अमु नास्ति. अं मध्ये सकारः न अन्तर्भूतः. अतः सन सरुः संसरुः तदेव तिष्ठति. अत्र ऋत्वं न आगच्छति. अत्र ऋत्वं न आगन्तव्यम् इति कारणेन सूत्रे अम्परे छवि इति उक्तम्. ज्ञातं वा न? तत्र अपवाद वा? ज्ञातं वा? अन्ना नास्ति वा? न तत्र अपवाद वा? अपवादरूपेण वा? अपवादः न. तत्र कृत्यं वदामि. सूत्रे नश्चव्यप्रशान् इत्यत्र अम्परे छवि इति कुतः उक्तम्? ज्ञातं वा? पदस्य किम् इति प्रश्नः कृतं किल. पदस्य इति किं हन्ति इति उक्तम्. तदेव अम्परे किम् अमुपरे छवि इति कुतः वक्तव्यम्? चौपरे इति उक्तं स्यात् इति चेत् संसरुः इत्यत्र न आगन्तव्यम् इति दृष्ट्या अम्परे इति उक्तम्. तत्र छौ अनन्तरम् अमु नास्ति. सन सरुः तकारः वर्तते. तकारात् परे सकारः भवति. अम् न भवति. अतः न आगच्छति. कोकिलः इत्यत्र आगत्य वर्तते. अन्यत्र त्रायस्व इत्यत्र वर्तते. परन्तु अत्र नास्ति. अतः एवमुक्तम्. हरये नमः. समीचीनं. हरये नमः. धन्यवादः. धन्यवादः. अन्ना पुनः कदा भवति इति पूर्वमेव वदतु. पाप नतालिया वर्तते किल. तस्य समीचीनतया न ज्ञायते. भवती वदतु. इदानीम् अद्य पुनः बुधवासरः. आम्. 10th. गुरुवासरः. बुधवासरः. अद्य बुधवासरः. इदानीं गुरुवासरे नास्ति. शुक्रवासरे. शुक्रवासरे भवति. अस्तु. शुक्रवासरे
मध्याह्ने पुनः 1:30 भवेत्। इदानीमेव। इदानीमेव मध्ये यथा कृतं तथा, यतः अहं बेङ्गलूरुनगरतः बाह्ये भवामि, अन्यत्र गन्तव्यं भवति भोजनं प्रति, अतः गृहे नास्मि। अतः 1:30 मध्ये कक्षा भवति LSK। भवती प्रेषयतु, वाट्सप् मध्ये प्रेषयतु।